ॐ श्री नमः श्रीमद्भगवद्गीता अथ पञ्चदशोऽध्यायः श्रीभगवानुवाच ऊर्ध्वमूलमधशाखम् अश्वत् हुरव्ययं छन्दांसि यस्य पर्णानि यस्तं विदशविदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसंततानि कर्माणु बंधीनि मनुष्यलोके न रूपमस्येह नान्तो न ना चादिर्न ना च मीनं सुविरूढमूलम् असङ्गशस्त्रेण धृणेण चित्वा ततः पदन्तत् परिमार्गितव्यं यस्मिन् गतान निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणि निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ता सुखदुःखसैष्ण्यैर्गच्छन्त्यमूढा पदमव्ययन्तत न भासयते सूर्यो न शशाङ्को न पावकः तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः प्रकृतिस्थानिकर्षति प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायोर्गति श्रोत्रै चक्षुस्पर्शने च रसनं घ्राणमेव च अधिष्ठायमनश्चायं विषयानुपसति उत्क्रामन्तं स्थितं वापि भुञ्जाना ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनंचेतसः यदादि जो जगद्भासयते खिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजोविद्धिमामकम् गामा च भूतानि धारयाम्यहमोजसा ृणामि चौषधि सर्वास् सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्रा पचाम्यन्यै चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिर्ज्ञानमपोहनै च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहम्

यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः यस्मत्क्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मिलोके वेदे च प्रथितः पुरुषोत्तमः पुरुषोत्तमं स सर्वविद भजति मां भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृ श्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्त नाम योगो नाम पञ्चदशोऽध्यायः ॐ श्रीकृष्णार्पणमस्ति